लीलयैव प्रतिक्षेद निजशस्त्रास्त्रवर्षिणी अनायस्तानना देवी स्तूयमाना सुरर्षिभिः मोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि क्रुद्धो दुःसटो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेष्विव हुतासनः निःश्वासान्मूचेयांश्च युध्यमाना रणेऽम्बिका एव सद्यः सम्भूता गणाः सहस्रशः योधुस्ते परशुभिर्भिन्दिपालासि पट्टिसैः नाशयन्तो सुरगणा देवी शक्त्योपनिहिताः अवादयन्त पटहान् गणान् शङ्खास्तथा परे मृदङ्गा च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिभिष्टिभिः खड्गादिभिश्च सदृशो निजघान् महासुरान् पातयामास चैवान्यान् घण्टाश्वन् विमोहितान् असुरान् भुविपासेन बद्ध्वा चान्यान्यकर्षयत् केचिद्विधा कृतास्तीक्ष्णैः खड्गपातैः तथा परे विपोथितानि पातेन गदया भुविशेरते वेमुश्च केचिद्रुधिरं मुशलेन विसंहताः केचिन्निपतिता भूमौ भिन्ना शूलेन वक्षसि निरन्तराः सर्वौघेण कृताः केचिद्रणाजिरे सेनानुगारिणः प्राणान् मोचुश्रीदशार्दनाः केशाश्चिद्बाहवश्चिन्नाश्चिन्नग्रीवास्तथा परे शिरांसपेतुरन्येषामन्ये मध्ये विदारिताः दिक्षिन्नजङ्घास्त्वपरे पेतुर्व्यां महासुराः एकबाहवच्चिच्चरणाः केचिद्देव्यादिधा कृताः छिन्नेऽपि चान्ये शिरसि पतिता पुनरुत्थिताः गबन्धायुधुर्देव्या गृहीतपरमायुधाः नरतुश्चापरे तत्र युद्धे तुर्लयास्ताः वन्धाश्चिन्नशिरसः खड्गशस्त्रशिपाणयः तिष्ठ तिष्ठेति भाषन्तो देवी मन्ये महासुराः पादितैरथनागास्वैर्सुरैश्च वसुन्धरा अगम्या सा भवत्तत्र यत्र भूत्समहारणः शोणितौघा महानद्या सद्यस्तत्र प्रशुश्रुवुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनां क्षणेन तन्महासैन्यमसुराणां दधाम्बिका निन्ये क्षयं यथा वह्ने शृणुदारुमहाचयं शतसिंहो महानादमृत्युजन्धुककेशरः शरीरेभ्यो मरारीणामसूनिव विचिन्वते देव्या गणैशतैस्तत्र कृतं युद्धं महासुरैः यथैषां तुत्सुर्देवाः पुष्पवृष्टिमुचो दिवि ॐ जय जय श्री मार्कण्डेय पुराणे सावर्णिके मनवन्तरे देवी महात्म्ये द्वितीयोत्सवः श्री जगदम्बार्पणमस्तु। अथ तृतीयोऽध्यायः ध्यानम् उद्दद्भानुसहस्रकान्तिमरुणां क्षमां शिरोमालिकां रक्तालिप्तपयोधरां जपवटे विद्यामभेतिं वरां हस्ताब्जैर्दधतीं त्रिनेत्रविलसत् वक्तारविन्दश्रियां देवीं मध्यैमां सुरत्नमुकुटां वन्दे रविन्दस्थिता। ॐ नमः शण्डिकाय। ॐ ऋषिरुवाच निहन्नमानं तस्यन्यमवलोक्य महासुरः सेनानिश्चित्सुरः कोपाद्वयो योद्धमथाम्बिकां सर्वेऽपि सर्ववर्षेण ववर्ष समरे सुरः यथा मेरुगिरे शृङ्गं तोयवर्षेण तोयदः गच्छत्वा ततो देवी लीलयैव सरोत्करान् जघान